एवं स्टिक्कर्ली इति आण्ड्राय्ड् मध्ये तन्त्रांशः अस्ति। तद् प्रथमं स्थापयतु। अधुना वाट्साप् मध्ये एतादृशधारा अहं स्थापयिष्यामि। तां धारां नुदतु। पूर्वमेव अस्माभिः स्टिक्कर्ली इति ऐप् योजितमस्ति अस्माकं दूरवाण्यां। तर्हि एवं दृश्यते। अहम् अत्र गेट् स्टिक्कर् इति नोदनं करोमि। एतत् अधुना लागिन् इति वदति। शक्यं चेत् लागिन् कर्तुं शक्यते, परन्तु तत् अनिवार्यम् इति नास्ति। इदानीम् एतादृशं दृश्यते। पश्यन्तु, अहं लागिन् न कृतवती। उपरि यद् एक्स् इति आसीत् तत्र अहं नोदनं कृतवती आसम्। इदानीम् एतादृशम् उद्घाटितमस्ति। दृश्यते एतानि स्टिकर्स् सन्ति इति दृश्यते। अहम् अधुना ऐड् टु वाट्साप् इति करोमि। किञ्चित् एड्स् इत्यादि आगच्छति। किञ्चित् अवधानेन एतत् भवतु। ऐड् अनन्तरम् अन्ते एक्स् आगच्छति। तस्य पिधानं कर्तुं शक्यते। द्विवारं त्रिवारम् ऐड् आगच्छति, तत्र विकल्पः नास्ति। पुनः द्वितीयम् एतद् विज्ञापनमस्ति। पुनः अत्र उपरि कोणे एक्स् सिम्बल् अस्ति, तत्र नोदनं कुर्मः। तृतीयम् ऐड् अस्ति, परन्तु अन्ते अस्माकं कार्यमपि भविष्यति। अभवत्। अधुना पुनः एकवारं पृच्छति, वुड् यू लैक् टु ऐड् संसोजी टु वाट्साप्? अत्र ऐड् इति पिञ्जं नुदतु। संसोजी हेस् बीन् एडेड् टु वाट्साप्। एवं रूपेण वयं संस्कृत स्टिक्कर्स् उपयोगं कर्तुं शक्नुमः वाट्साप् मध्ये। यदा स्टिक्कर्स् वाट्साप् मध्ये योजिताः भवन्ति तदा कथम् उपयोगः करणीयः नाम, किमपि वयम् उत्तरं दातुम् इच्छामः, तत्र एतद् एमोटिकान् तद् नुदामः। तत्र उपरि एमोटिकान् जिफ् एकं मुखं तथा एकं चतुष्कोणसदृशं दृश्यते, तत्र नोदनं करणीयं। तदा नोदनं क्रियते चेत् तत्र स्क्रोल् करणीयं किञ्चित् अधः। यदि वयं पश्यामः, पूर्वमेव योजितमासीत्, अतः अत्र दृश्यते। अधुना 8 चित्राणि अत्र योजितानि सन्ति। क्रमेण अहम् इतोपि योजयिष्यामि। तत्र भवता अधिकं किमपि न अग्रे न करणीयम्। एकवारं योजितं चेत् यदा सर्वर्तः अहं नूतनचित्राणि स्थापयामि, अत्र स्वयम् आगमिष्यति। धन्यवादः।